प्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्ठान्तेव सदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिम् स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे। विश्वं पश्यति कार्यकारणतया स्वस्वामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रात्मना भेदतः स्वप्ने जागृति वा एष पुरुषो माया परिभ्रान्तये तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बीजस्यान्तर्गतमङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलनावैचित्रचित्रायितं मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। सदात्मकमसत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात्करणात् भवेन न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। घटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिष्पन्दते जानामीति तमेव भान्तमनुभात्ते तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदु स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भ्रशंवादिनः मायाशक्तिविलासकल्पितमहाव्याप्तिं समस्तात्मनः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। राहुग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादनात् सान्निध्यात् करणोपसंहरणतो यो भूत् सुषुप्तः पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहं प्रत्यक् सदा स्फुर्ति स्वप्ने जागृति यो भवेन्न सुषुप्तो यो वै सुषुप्तः पुमान् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति नित्यशः स्वविमुखं यस्य प्रसादादहं पश्याम्यात्मनि मायया बहिरिवोद्भूतं यथा स्वप्नवत् इत्थं यस्य कृतेन वेदवचसा यो बोधयत्याश्रितान् तस्मै श्री
नम इदं श्रीदक्षिणामूर्तये। शरीरं स्थाणु यन्नास्ति पुरुषो नाहमित्यपि चक्षुरादिष्वहं बुद्धो तिष्ठामीति तद्भ्रमे। यस्य दोषो न किञ्चित् स्याददित्याया विनिर्गमे। श्रीदक्षिणामूर्तये श्रीदक्षिणामूर्तये।